तर्हि आरभामहे। किमित्युक्ते प्राग्रीश्वरान् निपाताः इति अस्माभिः आरब्धं यः, ततः निपातसंज्ञा भवति केषां चादयोः सत्त्वे इति सूत्रेण उक्तं। प्रादयः अपि ये अद्रव्यार्थाः तेषां निपातसंज्ञा उच्यते इति। अनन्तरं प्रादीनां क्रियायोगे उपसर्गसंज्ञा गतिसंज्ञा च उक्ता। एवं संज्ञाद्वयसमावेशः तत्र कृतः। निपातस्य प्रसङ्गः आसीत् इति हेतोः नव इति शब्दयोः तावत् प्रसङ्गः आगतः, अतः नवेति विभाषा इति सूत्रम् आरब्धम्। तत्र यः अंशः आसीत् किमित्युक्ते स्वं रूपं शब्दस्य शब्दसंज्ञा इति कृत्वा शब्दशास्त्रे शब्दस्य स्वं रूपं संज्ञे भवति इति हेतोः नवाशब्दयोरेव यदि अत्र विभाषा संज्ञा क्रियते तर्हि विभाषा श्वेः इत्यादि सूत्रेषु यत्र विभाषा इति पदं श्रूयते तत्र श्वेतेः नाम श्वेत्यस्य स्थाने नवाशब्दो आदेशत्वेन स्याताम् इति क्लेशः भवेत्। ततः प्रकृते तावत् नवाशब्दयोः न वा इत्यनयोः शब्दयोः यः अर्थः नाम न इत्यस्य यः अर्थः निषेधः, वा इत्यस्य यः अर्थः विकल्पः इति तयोः विभाषा संज्ञा भवति इति। किमर्थम् एतत् सूत्रम् आरम्भणीयम् इत्युक्ते मेध्योपशुः अनड्वान् विभाषितः इत्यत्र इत्यादि याज्ञिकप्रयोगेषु विभाषित विभाषा इत्यस्य विकल्पः इत्येव अर्थः उक्तः। अत्र तु निषेधस्यापि नाम सः अर्थः वक्तव्यः। एवञ्च निषेधविकल्पयोः विभाषा संज्ञा वक्तव्या इति हेतोः सूत्रारम्भः कृतः। तत्र अर्थः नाम न वा इत्यनयोः शब्दयोः यः अर्थः नाम निषेधः विकल्पश्च तस्य विभाषा संज्ञा भवति इति कथं तद्गम्यते इत्युक्ते न वा इति विभाषा एवं वर्तते किल। तत्र इति शब्दः यः मध्ये वर्तते तस्य उभयत्र अन्वयः न इति वा इति। तर्हि नवाशब्दयोः यः अर्थः नाम न इत्यस्य वा इत्यस्य विकल्पः इति तयोः विभाषा संज्ञा भवति इत्युक्तं। नाम इति शब्दः पदार्थविपर्यासकृत् भवति। पदार्थविपर्यासकृत् भवति इत्युक्ते प्रकृते न इति शब्दः एव वर्तते, तद्विहाय तस्य यः अर्थः भवति अर्थमेव नाम अर्थपरकत्वेन व्याख्यातुं तावत् इति शब्दः तत्र उपकरोति। सः तावत् पदार्थं नाम प्रकृते शब्दः एव दृश्यते, तर्हि तस्य विपर्यासं कृत्वा अर्थपर्यन्तं तस्य अर्थवर्णनं करोति। तर्हि न इत्यस्य यः अर्थः निषेधः, वा इत्यस्य यः अर्थः विकल्पः तयोः विभाषा संज्ञा स्यात् इत्युक्त्वा पुनश्च विभाषा त्रिविधा भवति शास्त्रे, प्राप्तविभाषा अप्राप्तविभाषा उभयत्र विभाषा च। तत्र प्राप्तविभाषायाम् अस्य सूत्रस्य उपयोगः नास्ति, अप्राप्तविभाषायामपि अस्य सूत्रस्य उपयोगः नास्ति, उभयत्र विभाषार्थं सूत्रमिदं भवति इति। तत्र उदाहरणानि क्षणमेकम् एकं क्षणं तत्र केचन तत्र जायिन् कर्तुं पृच्छन्ति, तेषां कापि समस्या आगता इति। कक्षा प्रचलति इति एतैः न ज्ञातं प्रायः, यतोहि मया तत्र प्लेट्फार्म् चेञ्ज् कुर्मः इत्युक्तम् आसीत्, परन्तु सूचनापि प्रेषिता अत्रैव। अत्र वाट्सप् ग्रूप् मध्ये मया सूचना प्रेषिता आसीत् किल सर्वेषां कृते, नाम पूर्वमेव अत्रैव भवति इति। एवञ्च उभयत्र विभाषार्थमिदं सूत्रं तत्र भवद्भिः पृष्टं, नाम सोदाहरणं प्रदर्शयति चेत् किञ्चित् वरं भवति इति। तत्र प्राप्तविभाषा नाम का उक्ता मया, यदा निषेधो वा विधित्वा यत्र अंशे प्राप्तः, एवं प्राप्ते विकल्पस्य आरम्भः क्रियते चेत् प्राप्तविभाषा इत्युच्यते।
यदा तु न प्राप्नोति एवं नाम अप्राप्तांशे विभाषा आरभ्यते चेत् अप्राप्त विभाषा यदा कस्मिंश्चित् अंशे नाम एकत्रैव सूत्रे एकस्मिन् अंशे प्राप्नोति अपरस्मिन् अंशे च न प्राप्नोति तदानीम् उभयत्र विभाषा इत्युच्यते एवं वर्तते तत्रैव अस्य उपयोगः इति तत्र एकैकम् उदाहरणम् आदौ प्रदर्शयामि ततः परं कथम् इति निरूपयिष्यामि व्याख्यानेन साकमेव अग्रे गच्छामः इदानीं पश्यन्तु तत्र प्राप्तविभाषा इत्यत्र प्राप्तविभाषा इत्यत्र विभाषा जसि जसाधारं यत् कार्यं शीभावाक्यम् इति इदानीं सम्यक् दृश्यते किल स्क्रीन् तत्र चैट् मध्ये एकवारं सूचयन्तु स्क्रीन् दृश्यमानमस्ति इति दृश्यते महोदय एवम् ओके गुड् एवञ्च अत्र पश्यन्तु प्राप्तविभाषा नाम विभाषा जसि इति सूत्रं वर्तते जसाधारं यत् कार्यं शीभावाक्यम् इति तत्र कर्तव्ये द्वन्द्वे उक्तसंज्ञा विकल्पेन भवति नाम सर्वनामसंज्ञा उक्तसंज्ञा नाम विकल्पेन इदानीं पश्यन्तु विभाषा जसि इति विभाषा आरब्धा कदा उदाहरणं भवति अस्य वर्णाश्रमेतरे वर्णाश्रमेतराः इति वस्तुतः द्वन्द्वे च इति सूत्रमस्ति तेन सूत्रेण किं कृतं नित्यतया निषेधः प्राप्तः तर्हि निषेधे प्राप्ते पुनः विकल्पः आरब्धः नाम द्वन्द्वे नित्यतया सर्वनामसंज्ञा न भवति इति निषेधः प्राप्तः इति निषेधे प्राप्ते इति प्राप्तांशे विकल्पस्य आरम्भः कृतः निषेधे प्राप्ते तस्मात् प्राप्तविभाषा अत्र उच्यते वर्णाश्रमेतराणां तत्र उदाहरणं भवति अस्य द्वन्द्वे च इत्यस्य परन्तु जसि तावत् यदा जस् प्रत्ययः क्रियते नाम जसः स्थाने यदा शीभावः कर्तव्यः तदानीं तु नाम यः निषेधः प्राप्तः तत्र विकल्पः भवति तर्हि सः निषेधः विकल्पेन प्रवर्तते एकवारं भवति तदानीं वर्णाश्रमेतरे इति रूपं भवति यदा तत्र जसः स्थाने शीभावः न क्रियते तदानीं वर्णाश्रमेतराः इति रूपं भविष्यति अत्र तावत् निषेधे प्राप्ति विकल्पारम्भः अत्र अप्राप्ति इति नोच्यते निषेधे प्राप्ति नाम प्राप्तां उच्यते इति कारणात् एतादृशरीत्या अत्र अर्थः व्याख्येयः एवम् अनन्तरम् अप्राप्तविभाषां प्रति आगच्छन्ति अप्राप्तविभाषा इत्यत्र पश्यन्तु पीयस्य ङित्सूपसङ्ख्यानम् इति वार्तिकं तत्र सर्वनामप्रसङ्गे आगच्छति पीयस्य ङित्सूपसङ्ख्यानम् उदाहरणं किं द्वितीयस्मै द्वितीयाय एतादृशस्थलेषु द्वितीयस्मै द्वितीयाय इति उदाहरणं नाम तीय इति प्रत्ययः भवति किल द्वेस्तीयः इत्यादि तत्र द्वितीयशब्दः यदा भवति तर्हि तीयप्रत्ययस्य तत्र पाठः नास्ति सर्वादिगणे सर्वादिगणे पाठाभावे सर्वनामसंज्ञायाम् अप्राप्तायां विभाषायाः आरम्भः कृतः नाम पूर्वं निषेधे प्राप्ति नाम प्राप्तांशे तावत् विभाषायाः आरम्भः अत्र अप्राप्तांशे विभाषारम्भः इति अप्राप्तविभाषा इति उच्यते अतएव यदा तत्र विकल्पेन तीयस्य ङित्सूप उपसङ्ख्यानं कर्तव्यम् इत्युच्यते तर्हि तावत् द्वितीयस्मै द्वितीयाय इति रूपद्वयं भविष्यति एकवारं यदा भवति सर्वनामसंज्ञा तदानीं द्वितीयस्मै इति स्मै इति आदेशः भविष्यति यदा सर्वनामसंज्ञा न भवति तर्हि द्वितीयाय इत्येव रूपं स्मै इति आदेशः न भवति इति इदानीम् आगच्छन्तु उभयत्र विभाषा यत्र अस्य सूत्रस्य प्रयोजनं भवति उभयत्र विभाषायाः उदाहरणं भवति विभाषा श्वेः इति तत्र श्वयतेः नाम श्वी इति धातुः वर्तते तत्र सम्प्रसारणं भवति विकल्पेन कदा लिटि यङि च इति उच्यते
तत्र श्वयतेः सम्प्रसारणं विकल्पेन क्रियते लिटि यङि तत्र लिटि तावत् पश्यन्तु लिट्लकारे शुशाव शिश्वाय शुशुवतुः शिश्वीयतुः इत्यादि उदाहरणानि भवन्ति एवं वर्तते तत्र लिटि तावत् पश्यन्तु द्विवचन बहुवचनेषु यतोहि असंयोगाल् लिटकित् इति एकं सूत्रमस्ति असंयोगाल् लिटकित् इति अपित् अंशे अपित् लिट् कित् भवति असंयोगात् परः अपित् लिट् कित् भवति इति हेतोः अत्र नलः स्थाने नाम तिपः स्थाने यः नलादेशः भवति स तु पित् इति उक्त्वा एकवचने तत्र तावत् कित्वं न भवति परन्तु द्विवचन बहुवचनेषु अतुस् उस् इति इत्यादिषु अपित्सु वतिस्वपेजादीनां किति इति अंशे नित्यं प्राप्नोति नाम नित्यं सम्प्रसारणं तत्र प्राप्तं वतिस्वपेजादीनां किति इति तत्र नित्यं सम्प्रसारणं प्राप्नोति एवं अनन्तरं पित्सु तावत् पश्यन्तु पित्सु नाम एकवचनेषु तत्र अपित् लिट् एव कित् भवति अपित् लिट् कित् भवति पित् लिट् कित् न भवति इत्युक्ते तत्र तावत् सम्प्रसारणं न प्राप्नोत्येव एवम् उक्तं तर्हि पश्यन्तु अपित्सु नाम यत्र कित्वम् अस्ति तत्र वचिस्वपेयादीनां किति इति नित्यं सम्प्रसारणं प्राप्नोति एवं पित्सु तु एकवचनेषु कित्वाभावात् सम्प्रसारणं न प्राप्नोति तर्हि एकस्मिन् अंशे प्राप्तिः एकस्मिन् अंशे अप्राप्तिः एतादृश अवस्थायां विभाषा इति आरब्धम् प्राप्तांशोऽपि यत्र वर्तते अप्राप्तांशोऽपि यत्र वर्तते तत्र एकस्मिन्नेव अंशे नाम एकस्मिन् अंशे प्राप्ते अपरस्मिन् अंशे अप्राप्ते उभयत्र विभाषा इति अत्र अस्य सूत्रस्य उपयोगः भवति इदानीं पश्यन्तु अत्र व्याख्यानं यद् मया पुस्तकं प्रेषितं तत्र पेज् नम्बर् 23 वर्तते तत्र अत्र व्याख्याने इतः आरभ्य वर्तते किमित्युक्ते नाम एकस्मिन् अंशे प्राप्नोति एकस्मिन् अंशे न प्राप्नोति तत्रैव अस्य उपयोगः इति कथम् इत्युक्ते इदानीं यदि नवेति विभाषा इति सूत्रं नास्ति इति मन्यतां पेज् नम्बर् 23 तः प्रागत्रैव पश्यन्तु असंयोगात् लिट् कित् इति कित्वस्य अपित्सु एव प्रवर्तते एवञ्च प्राप्ते अप्राप्ते आरम्भात् विभाषास्व इति उभयत्र विभाषा इति तत्र यदि इतः आरभ्य पठनीयं तत्र यदि नवेति विभाषा इति सूत्रं नारभ्येत इत्यारभ्य पठनीयं पेज् नम्बर् 22 अन्ते लाइन् नम्बर् अधस्तात् 3 थर्ड लाइन् तर्हि नवेति विभाषा इति सूत्रं नारभ्येत तर्हि अनड्वान् विभाषते इत्यादि याज्ञिकप्रयोग इव विभाषाश्वेः इत्यत्रापि केवल विकल्पः एव प्रतीयेत तर्हि भावः अभावश्च द्वयं तावत् विकल्पः विकल्प इत्युक्ते भावोऽपि भवति अभावोऽपि भवति तर्हि विकल्पः एव प्रतीयते ततश्च विभाषाश्रुतौ प्रवृत्तिः तदभावश्च इति द्वयमपि विधेयं नाम किं कर्तव्यं यदा तावत् विकल्पः एव प्रतीयते तर्हि विभाषाश्रुतौ प्रवृत्तिः अनन्तरं तदभाव एतद्द्वयमपि विधेयं भवति इति लभ्यते तत्र यदि विभाषाश्वे इति विकल्पः विधिमुखः इति मन्यतां नाम विभाषाश्व इत्यत्र विकल्पः विधिमुखः नाम कर्तव्यं यतोहि तत्र विकल्पो नाम किम् एकवारं क्रियते एकवारं न क्रियते तदा यदा विधिमुखो नाम कर्तव्यम् इति उच्यते तर्हि लिटि श्वयतेः सम्प्रसारणं भवति न भवति पित्सु एव विकल्पस्य प्रवृत्तिः स्यात् तर्हि श्वयतेः सम्प्रसारणं भवति न भवति इति पित्सु एव विकल्पस्य प्रवृत्तिः स्यात् इति कुतः पित्सु तावत् किमस्ति भवनांशः विधेयः खलु तर्हि कुत्र न प्राप्नोति वस्तुतः पित्सु तावत् कित् नास्ति कित्वं नास्ति तर्हि कित्वाभावे एकवचनादिषु नाम अपित् स्थाने असंयोगात् लिट् इति उच्यते खलु तर्हि अपित् लिट् कित् भवति तर्हि अपित् लिट् इदं तु पित् लिट् वर्तते तर्हि तत्र तावत् न प्राप्नोति स्म तर्हि तत्रैव प्रवृत्तिः स्यात् पित्सु एव एवमुच्यते
अत्र यः निषेधांशः वर्तते न प्राप्नोति सः निषेधांशः ऑलरेडी तत्र अस्ति एव। तत्र हि सम्प्रसारणस्य वचिस्वपि इति विहितस्य अप्राप्तत्वेन प्रथमः भवनांशो विधेयः। तर्हि विधिमुखेन प्रवृत्ति इत्युक्ते यत्र न प्राप्नोति तत्र विधानं कर्तव्यं। तस्य पाक्षिकत्वाय न भवति इत्यपि विधेयं। तर्हि तत् न भवति इत्यपि वक्तव्यं भवति। अनन्तरं कित्सु तु प्रवृत्तिः न स्यात्। कुतः? तेषु तावत् वचिस्वपि इत्यादीनां किति इति प्राप्तत्वात्। तत्र प्राप्तांशः वर्तते एव। तत्र तु प्राप्तं नाम यत्र न प्राप्नोति तत्र विधानं कर्तव्यम्, अनन्तरं तत्र विकल्पोऽपि कर्तव्यः इति। तर्हि तस्मिन्नेव अंशे विकल्पः भवति। कित्सु अस्य प्रवृत्तिः नास्ति, यतोहि तत्र भवनांशः वर्तते एव, अवश्यं तत्र भवत्येव। तर्हि तत्र विकल्पः न प्रवर्तते। एवञ्च प्रथमं भवनांशः न विधेयः, न भवति इत्येव विधेयः इति। एवञ्च उभयश विधेयत्वात् उभयत्र अत्र किं भवति, तर्हि किं जातम् इदानीं? पाक्षिकत्वाय एवञ्च भवनांशः विधेयः प्रथमं। तर्हि पाक्षिकत्वाय नाम उभयांशस्य विधेयत्वलाभात् तत्र विकल्पविधिरेव न प्रवर्तते। तत्र नित्यमेव सम्प्रसारणं स्यात्। कुत्र? कित्सु। यदि तु विकल्पः निषेधमुखः लिटि श्रूयते सम्प्रसारणं न भवति तर्हि कित्सु एव प्रवृत्तिः स्यात्। यदि विकल्पः निषेधमुखः इति, यतोहि तत्र एतद्द्वयमपि अस्माभिः उच्यते किल, नाम भवति न भवति इति अंशद्वयमपि उच्यते। तर्हि अंशद्वयमपि उच्यते चेत् विकल्पः यदा निषेधमुखः न भवति इति वक्तव्यं, तर्हि श्वयतेः सम्प्रसारणं लिटि न भवति। तर्हि कुत्र न भवति? यत्र पूर्वम् आसीत् तत्र निषेधः वक्तव्यः। तर्हि कित्सु तु प्राप्तमेव आसीत् वचिस्वपि यजादीनां किति इति। एवञ्च वचिस्वपि इति प्राप्तत्वात् न भवति इति प्रथमं विधेयम्। एवम् उक्त्वा अभवनस्य पाक्षिकत्वलाभाय भवति इत्यपि तत्र वक्तव्यम्। अस्तु, तर्हि तत्र भवति न भवति इति एतद् उभयमपि विहितं, परन्तु पित्सु तावत् प्रवृत्तिः न भवति, यतोहि तत्र निषेधः ऑलरेडी वर्तते। तत्र निषेधांशे खलु एतद् विकल्पः वक्तव्यः। तर्हि निषेधांशः तत्र स्वतः अस्ति इति कारणात् तत्र नाम यत्र प्राप्तिः तत्र निषेधः वक्तव्यः किल। तर्हि अत्र तु न प्राप्नोति एव, तर्हि पित्सु प्रवृत्तिरेव न भवति। कुतः? तत्र सम्प्रसारणस्य अप्राप्ततया न भवति इति अंशः तत्र पूर्वमेव वर्तते। तर्हि तस्य तावत् विधिः तत्र कर्तुं न शक्यते इति। अनया रीत्या एतादृशे स्थले किं जातं? यदि एकस्मिन् अंशे अस्माभिः नाम भवनांशः, तर्हि प्राप्तांशे यदि प्राप्तिः उच्यते एवं तदेव। अतः प्राप्तविभाषायां यदि उच्यते तर्हि तत्र भवनांशस्य प्राप्तत्वेन, भवनांशः तत्र प्राप्त एव, तर्हि तत्र तस्य विधिः कर्तुं न शक्यते। एवम् अप्राप्तांशेऽपि अस्य उपयोगः नास्ति, यतोहि अभवनांशः तत्र सिद्धः एव, अतः तस्यापि विधित्वं भवितुं न अर्हति। परन्तु यदा तत्र उभयत्र विभाषा भवति, उभयत्र विभाषा इत्युक्ते तत्र भवनांशोऽपि अस्ति अभवनांशोऽपि अस्ति, तर्हि तादृशस्थले किं जायते? तादृश नाम यत्र प्राप्तविभाषा अप्राप्तविभाषा इति उभयत्र विभाषा यत्र उच्यते, तर्हि यत्रांशे प्राप्नोति तत्र न प्राप्नोति इति विकल्पः वक्तव्यः, यत्रांशे न प्राप्नोति तत्र प्राप्नोति इति विधिमुखेन तादृशरीत्या वक्तव्यम् इति। एतादृशे स्थले एव अस्य प्रवृत्तिर्भवति इत्युच्यते। अतः विभाषास्वे इति उभयत्र विभाषायाम् अनया रीत्या अस्माभिः उक्तम्। अवगतं किल? नाम भवद्भिः उदाहरणेन वक्तव्यम् इति उक्तमासीत्। मया तत्र ग्रन्थस्य नाम पङ्क्तिरपि भवतां कृते तथैव प्रदर्शिता। कुतः इत्युक्ते व्याख्यायां बहु वर्तते, अतः अपेक्षितांशः भवद्भिः द्रष्टव्यः इति हेतोः तत्र प्रदर्शितम् इति। पाक्षिकत्वं नाम किम् इति? पाक्षिकत्वं नाम तदेव विकल्पः। पाक्षिकः नाम अस्मिन् पक्षे भवति अस्मिन् पक्षे न भवति इति पाक्षिकत्वम्।
अतः अयं यः अंशः वर्तते पुनरपि एकवारं सूचयामि संक्षेपेण। प्राप्तविभाषायां किमुक्तम् अस्य उपयोगः नास्ति। एतादृश नाम नवेति विभाषा इति सूत्रस्य उपयोगः तत्र नास्ति प्राप्तविभाषायां। यतोहि तत्र भवनांशः सिद्ध एव, प्राप्नोति इति अंशस्तु सिद्ध एव। अतः तत्र प्राप्त्यंशस्य नाम अत्र निषेधविकल्प एतत् यदा आरब्धम् अस्माभिः तर्हि भवति न भवति एतत् द्वयमपि भवनांशः अभावांशश्च नाम भावांशः अभावांश उभयमपि तत्र प्रवर्तनीयं किल, परन्तु तत्र भवनांशस्तु वर्तते एव, भावांशः तत्र सिद्धः एव। अतः तस्य प्रवृत्ति कर्तुं न शक्यते इति हेतोः इदं सूत्रं तत्र न प्रवर्तते। यदि अर्धांशः अस्माभिः विधातुं न शक्यते। इदानीम् इक्वः कः स्थाने यण् स्यात् इत्युक्ते इकार उकार विषये यण् भवति, ऋकार लकार विषये यण् न भवति इति अर्धांशः तथा प्रवर्तयितुं न शक्यते किल कुत्रापि। प्रवर्तते चेत् चतुर्षु वर्णेषु नाम तत्र चत्वारः वर्णाः आदेशत्वेन भवन्ति, एवं किल। चतुर्णां वर्णानां स्थाने चत्वारः आदेशत्वेन भवन्ति, तत्र द्वयोः विषये प्रवर्तते न प्रवर्तते इति तथा नास्ति किल। अतः तद्वत् यः भवनांशः स्वतः तत्र वर्तते प्राप्तविभाषायां, तत्र भवनांशः विधातुं न शक्यते, केवलम् अभवनांश एव तत्र अस्ति इति हेतोः तत्र विधेः अर्हत्वं नास्ति, विधातुं न शक्यते भवनांशः, अतः तत्र उपयोगः नास्ति। अप्राप्तविभाषायाम् अभावांशः तत्र वर्तते, तर्हि तत्र अभावांशः सिद्धः एव, तर्हि तस्यापि विध्यर्हत्वं नास्ति, तत्र तस्य विधानस्य अपेक्षा नास्ति इति तत्रापि उपयोगः नास्ति। परन्तु विभाषा श्वेः इत्यत्र किमस्ति इत्यत्र एकत्र भावांशः वर्तते, तस्मिन्नेव सूत्रे नाम पश्यन्तु, भावांशोऽपि वर्तते अभावांशोऽपि अस्ति, तर्हि तत्रैव इदं सूत्रम् उपयोगाय भवति। कथं किमुक्तं मया, लिटि सम्प्रसारणं स्यात् श्वयतेः विकल्पेन इत्युक्तम्। तर्हि श्वी धातुः यः वर्तते तत्र लिटि तावत् किं भवति, तिप् तस्जि इत्यादयः वर्तन्ते, तेषां स्थाने नल् अतुसु इत्यादयः प्रत्ययाः तत्र भवन्ति आदेशत्वेन। तर्हि तिप् इति यद् वर्तते तत् पित् वर्तते, तर्हि एकवचने पित्वमस्ति, सूत्रं वर्तते अन्यदेकम् असंयोगाल् लिटकित् इति। तर्हि असंयोगाल् लिटकित् इति यत् सूत्रमस्ति तत्र तेन सूत्रेण अपित् लिट् एव कित् भवति, एवं। तर्हि अपित् लिट् एव कित् भवति इति हेतोः अतुसु उस् इत्यादिषु किं वर्तते, तत्र अपित् लिट् वर्तते इति हेतोः किदंशः नाम कित्वं तत्र अतिदिश्यते। यदा तत्र कित्वम् अतिदिश्यते तर्हि कित्वांशे नाम किदंशे तावत् तत्र वचिस्वपययादीनां किति इति नित्यतया सम्प्रसारणं प्राप्नोति, सम्प्रसारणं तत्र कर्तुं शक्यते, परन्तु पित्सु न भवति इति। तर्हि तत्र न प्राप्नोति पित्सु एकवचनं, यतोहि कित् नास्ति, वचिस्वपययादीनां किति इति यदा कित् भवति तदानीमेव प्रवृत्तिमर्हति। अतः अपित् नाम पित् स्थले पित्सु नाम अकित् नाम यत्र किदंशः नास्ति तत्र तु प्राप्तिः नासीत्, किदंशे तावत् प्राप्तिः आसीत्। एवञ्च एकस्मिन् अंशे प्राप्तिः अपरस्मिन् अंशे अप्राप्तिः, तर्हि प्राप्तविभाषा अप्राप्तविभाषा उभयत्र विभाषा इति एकत्रैव वर्तते, तस्मात् उभयत्र विभाषा इति नाम। तर्हि सम्प्रसारणं इज्ञानः सम्प्रसारणम् इति नाम इको यणचि इति सूत्रेण यदुच्यते तस्य विपरीतं क्रियताम्। इकः यण् अचि इति यद् वर्तते, इकः स्थाने यण् भवति, इज्ञानः सम्प्रसारणं, यणः इक् भवति तत् सम्प्रसारणसंज्ञम् इति, इज्ञानः सम्प्रसारणम् इति सम्प्रसारणसंज्ञा विधायकं सूत्रम्। एवञ्च किदंशे प्राप्नोति अगिदंशे नाम पित्सु न प्राप्नोति इति अत्र यद् वर्तते, तर्हि उभयत्र विभाषायाम् एतत् सूत्रं कथं प्रवर्तते इत्युक्ते अस्माभिः तत्र विकल्प इत्यनेन भावांशः भावांशः इति सामान्यतया उच्यते। अत्र निषेधोऽपि वर्तते इति हेतोः निषेधविकल्पयोः विभाषा संज्ञा भवति इति कारणात् यत्र निषेधांशः नाम यत्र प्राप्तिः वर्तते तर्हि प्राप्त्यंशे आदौ प्राप्तिः विधेया, अनन्तरं तत्र अभावोऽपि वक्तव्यः न भवति इति। अभावांशे अभावांशम् उक्त्वा नाम अभावांशे तावत् भावांशः सिद्धः नास्ति, तर्हि तत्र भावांशः वक्तव्यः, अभावांशः तत्र विकल्प्यते इति। तद्रीत्या
तत्रैव किं जायते उभयत्र विभाषा यत्र यत्र वर्तते तत्रैव एतस्य सूत्रस्य उपयोगः इति तस्मात् नवेति विभाषा इति सूत्रम् उभयत्र विभाषार्थम् इति वर्तते इति भवद्भिः अवगतम् इति मन्ये। अवगतमेव स्यात्। एवम् इदानीं तावत् अग्रिमं सूत्रमस्ति स्वं रूपं शब्दस्य शब्दसंज्ञा इति। पश्यन्तु नवेति विभाषा इति सूत्रप्रसङ्ग नाम सूत्रवर्णनवेलायाम् अस्माभिः किं प्रतिपादितम्? इति शब्दः वर्तते इति हेतोः न वा इत्यनयोः यौ अर्थौ निषेधविकल्पौ तयोः विभाषा संज्ञा भवति। यद्यपि तत्र नाम अत्र शब्दशास्त्रे शब्दस्यैव संज्ञा नाम शब्दशास्त्रे शब्दस्यैव प्राधान्यात् तस्यैव स्वरूपस्य संज्ञा वक्तव्या किल इति हेतोः न वा इति शब्दौ तत्र संज्ञिनौ भवेतां कदाचित् नाम सः क्लेशः भवति इति हेतोः इति शब्देन पदार्थ विपर्यासकृत्य इति शब्दः वर्तते तेन तत्र अर्थस्य संज्ञा उक्ता। एवं तर्हि तस्मिन् प्रसङ्गे स्वं रूपं नाम शब्दस्य स्वं रूपं यद्वर्तते तस्यैव संज्ञा भवति इति कथं ज्ञातं? स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यस्य प्रस्तावः आगतः मध्ये। अतः झटिति दीक्षितेन अनन्तरं सूत्रं तदेव लिखितं। किं? स्वं रूपं शब्दस्य शब्दसंज्ञा शब्दस्य स्वं रूपं संज्ञि शब्दस्य स्वं रूपं संज्ञि शब्दशास्त्रे या संज्ञा तां विना इति तत्र वृत्तिः वर्तते। किमर्थम् इदं सूत्रम् आरब्धम् इत्युक्ते इदानीं लोके यः अपि मया उदाहरणं प्रदर्शितमासीत् नवेति विभाषा इति सूत्रप्रसङ्गे लोके पदार्थेन कार्यं सम्भवति। एवं यथा जलमानय घटमानय इत्युक्ते इदानीं घटम् आनय इत्युच्यते चेत् घटस्य नाम कम्बुग्रीवादिमतः पदार्थस्य नाम घट इति शब्दस्य यः अर्थः लोके नाम कश्चन पदार्थः तस्य आनयनं भवति। एवं न तु घटशब्दस्य आनयनम् इति। एवं किल? लोके तु तथा वर्तते। परन्तु किं शास्त्रे तथा वक्तुं शक्यते वा? अग्नेर्ढक् अग्निशब्दात् ढक् प्रत्ययो भवति। किम्? अग्निशब्दात् ढक् प्रत्ययो भवति स च ढक् प्रत्ययः शब्दादेव भविष्यति न तु अग्निपर्यायवाचकः वह्निशब्दो वा। तत्र वह्नि इत्यादीनां कथं प्राप्नोति इत्यपि वक्ष्यामि। तत्र अग्नि इत्यस्य वाच्यं किं भवति? अङ्गारादिकं ततः न भवति। राज्ञः यत् इति वर्तते राजन् शब्दात् यत् भवति इति। तर्हि राजन् शब्दात् यत् भवति राजश्वशुराद् यत् इति श्वशुरशब्दात् यत् भवति राजा यः वर्तते तस्मात् वा श्वशुरः यः अस्ति ततः प्रत्ययो कर्तुं शक्यते वा? नास्ति किल इत्यादिरीत्या अस्माभिः शब्दशास्त्रे एवम् उच्यते। तर्हि अर्थेन तु तत्र न सम्भवति। नाम शब्दस्य यः अर्थः वर्तते तस्य तु नाम वह्निवातादीनाम् उपस्थितानां लौकिकरीत्या ये अर्थाः वर्तन्ते ततः ढगादिप्रत्ययानां सम्भवः नास्ति पूर्वपर्यः। एवं तर्हि प्रातिपदिकादिति अधिकारः अस्ति किल? एते ये प्रत्ययाः भवन्ति प्रातिपदिकात् भवन्ति इत्यस्ति ज्ञाप्रातिपदिकात्। तर्हि प्रातिपदिकादित्यधिकारः स्वीक्रियते चेत् प्रातिपदिकात् प्रत्ययाः भवन्ति। अस्तु तर्हि अग्नेर्ढक् अग्नि इति प्रातिपदिकात् प्रत्ययो भवति इत्युच्यते। तर्हि तस्य ये पर्यायशब्दाः वह्निः इत्यादिकम् अनलः इत्यादिकं तेभ्यः अपि प्राप्नोति ढक् प्रत्ययः। यतोहि क्वचित् उच्यते अर्थस्य अर्थनिबन्धनीयं संज्ञा इत्यादि रीत्या तत्र कारकप्रकरणे आगतम्। पारिभाषिको वा किं तत्र कस्मिन् विषये पारिभाषिकत्वं पृच्छन्ति भोः MVR शास्त्री महोदय? यदा विभाषा इति टेक्निकल् टर्म् अस्ति वा? एवम् अत्र टेक्निकल् कुतः इत्युक्ते लोकविभाषा इत्यस्य कः अर्थः? लोके विभाषा इत्यस्य विकल्पः इत्यर्थः।
एकवारं भवति एकवारं न भवति इति सः अंशः यद्यपि अर्थात् तत्र लभ्यते, परन्तु विकल्प इत्यस्यैव तत्र वर्तते। अत्र निषेधस्यापि पश्यन्तु, तत्र विकल्पमात्रस्य विभाषासंज्ञा लोके अस्ति, अत्र तु विभाषा इत्यनेन शास्त्रे निषेधोऽपि गृह्यते विकल्पोऽपि गृह्यते। अवगतम्? अतः टेक्निकल यूज भवति अस्य नाम विभाषा इत्यस्य। अत एव अन्यत्र स्यां वा इति यत्र यत्र प्रयुक्तं तत्र तद्रीत्यैव अस्माभिः ज्ञातव्यम्। एवं एवञ्च इदानीं तत्र किम् उक्तम्? अग्नेर्ढक्, राज्ञो यत् राजश्वसुराद्यत् इत्यादि ये प्रत्ययाः सन्ति तेभ्यः शब्देभ्यः एव भवन्ति, तेषां ये अर्थाः सन्ति तैस्तु कर्तुं न शक्यन्ते। अतः प्रातिपदिकादि अधिकारः अस्ति इति हेतोः इदानीम् अग्निशब्दस्य ये नाम अग्नि इति प्रातिपदिकात् ढक् प्रत्ययः सिद्ध्यति, नो प्रॉब्लम। परन्तु अग्निशब्दपर्यायाः ये वह्निः अनन्तरम् अनलः इति ये शब्दाः सन्ति तेभ्यः अपि स्यात्। एवं तदर्थवाचकाः एते सन्ति इति। अनन्तरम् इदानीं राज्ञो यत् इति अस्ति, राजश्वसुराद्यत् इति अस्ति, तर्हि राजन् इत्यस्य पर्यायवाचकः नृपः भूपतिः इत्यादि तेभ्यः अपि स्यात् इति प्रसक्तिः भवति, अतिप्रसक्तिः भवति। अतः किमुक्तं? शब्दस्य स्वं रूपं संज्ञी। अत्र शास्त्रे शब्दशास्त्रे शब्दस्य स्वं रूपं, स्वं नाम स्वीयं, स्वयमेव, रूपम् इति रूपशब्दः, अत एव तत्र तस्य अपेक्षा नास्ति, स्वम् इत्यनेनैव रूप इत्यस्यापि ग्रहणं भवति इति अग्रे तत्र वक्ष्यते। एवञ्च शब्दस्य स्वं यद्भवति, स्वं किं? तद् रूपमेव। तर्हि शब्दस्य यत् स्वरूपम् अस्ति आनुपूर्वी। इदानीम् अग्नेर्ढक् इत्युक्तम् इत्युक्ते अग्निशब्दात् ढक् भवति इत्युक्ते अकार गकार नकार इकार या आनुपूर्वी वर्तते, अग्नि इति अग्नि इति आनुपूर्वी वर्तते, तस्याः आनुपूर्वेः एव, तस्याः अनुपूर्व्याः एव तत्र नाम यत् डक् प्रत्ययः भविष्यति इति वर्तते, नाम स्वरूपमेव गृह्यते इति। तर्हि शब्दस्य स्वं रूपं संज्ञी इति उच्यते। तर्हि तथा उच्यते चेत् पुनः किम् उक्तं? शब्दस्य अशब्दसंज्ञा इति। तर्हि अशब्दसंज्ञा इत्यत्र कथं वक्तव्यम् इति? शब्दस्य स्वं रूपं संज्ञी भवति, परन्तु शब्दशास्त्रे या संज्ञा तां विना इति। किमर्थं तथा वक्तव्यम् इत्युक्ते शब्दशास्त्रे या संज्ञा कृता अस्माभिः, इदानीं दाधाग्वदाप् इति गुसंज्ञा विहिता, दाधा ग्वदाप् इति। दारूपा धारूपाश्च धातवः गुसंज्ञकाः भवन्ति इति वर्तते। दारूपा धारूपाश्च धातवः गुसंज्ञकाः भवन्ति, दाप् देपो न इति अदाप् इति निषेधः इति। तत्र घु इति वर्तते किल? तर्हि घु इति संज्ञा, घुसंज्ञा विहिता दारूपाणां धारूपाणां च धातूनां। तर्हि घु इति संज्ञा विहिता, तत्र घु इत्युक्ते इदानीम् अन्यः कश्चन धातुः भवति, घु शब्दे इति। तर्हि घु शब्दे इति धातोः घुसंज्ञा नास्ति, स्वरूपमेव किल तत्र। किमुक्तं भवद्भिः? शब्दशास्त्रे शब्दस्य स्वं रूपं संज्ञी, शब्दस्य स्वं रूपं यदस्ति तत् संज्ञी अस्ति। तर्हि शब्दशास्त्रे घुसंज्ञा विहिता, एवं दादाग्वदाप् इति। तर्हि दारूपाः धारूपाश्च घुसंज्ञकाः भवन्ति, तर्हि घु इत्यस्य घुसंज्ञा भवति वा? यतोहि स्वरूपं खलु तत्र वर्तते। इत्युक्ते घु शब्दे इति यः धातुः भवति तस्य तु सा संज्ञा नास्ति। कथं ज्ञायते? अशब्दसंज्ञा इति तत्र प्रतिषेधः उच्यते, परिभाषा कृतः। तर्हि स्वरूपं शब्दस्य अशब्दसंज्ञा, अशब्दसंज्ञा इत्यत्र कथं समासः इत्युक्ते तत्र भ्रान्तिः न स्यात्। शब्दस्य संज्ञा शब्दसंज्ञा इति षष्ठीसमासः नैव कर्तव्यः, अपि तु शब्दे संज्ञा शब्दसंज्ञा अशब्दसंज्ञा न शब्दसंज्ञा अशब्दसंज्ञा इति। नाम शब्दे इत्युक्ते शब्दशब्दः अत्र शब्दशास्त्रपरः इति, शब्दे संज्ञा इति। तर्हि शब्दे नाम शब्दशास्त्रं, शब्द इत्यनेन शब्दशास्त्रम् इति गृह्यते। तर्हि शब्दशब्दः अत्र शब्दशास्त्रपरः भवति, तस्मात् शब्दशास्त्रे या संज्ञा तां विना अशब्दसंज्ञा इति उच्यते इति अनया रीत्या अत्र एतत् उक्तम्। एवम् उक्ते इदानीं
इदम् अवगतं किल? शब्दस्य नाम स्वरूपं शब्दस्य अशब्दसंज्ञा इति तत्र संशयः नास्ति किल? अग्रे गन्तुं शक्यते? एवं तर्हि इदानीं शब्दशास्त्रे किं भवति? शब्दस्य स्वं रूपं संज्ञी भवति। संज्ञी इत्युक्ते संज्ञा अस्य अस्ति इति संज्ञी। एवं संज्ञा अस्य अस्ति इति संज्ञी इति उच्यते। शब्दशास्त्रे संज्ञा तां विना इति। तर्हि यत्र शब्दस्य स्वरूपं गृह्यते तस्यैव तत्र सा संज्ञा विधीयते, चिन्ता नास्ति। परन्तु क्वचित् अग्रिमसूत्रम् अस्ति येन विधिस्तदन्तस्य, क्वचित् तदन्तस्यापि संज्ञा कर्तव्या। एवं वर्तते। इदानीम् एरच् इति सूत्रमस्ति। तत्र अस्माभिः कथम् अर्थः वर्ण्यते? ईवर्णान्तात् धातोः, ईवर्णान्तात् धातोः अच् प्रत्ययः भवति इत्युच्यते। ईवर्णान्तात् इति कथं? धातोः इत्यधिकारे एरच् इत्युक्तं, तर्हि एः इति ई इत्यस्य पञ्चमी। एवं तर्हि ई वर्णान्तात् इत्युक्ते केवलम् इकारादेव, नाम इकाररूपः यः धातुः इण्गतौ इत्यादिषु तत्रैव अयः इति एतादृशरीत्या प्रत्ययः स्यात्, नाम अच् प्रत्ययः स्यात् एरच् इत्यत्र। परन्तु ईवर्णान्तः नाम जी जये चीचये इति धातुः भवति किल, सः ईवर्णान्तः धातुः भवति। तस्मात् न स्यात्। कुतः? शब्दस्य स्वं रूपं संज्ञी, तर्हि एः रच् इति। स्क्रीन् द्वारा एकवारं प्रदर्शयामि भवतां कृते विलिख्य। इदानीं पश्यन्तु, एरच् इति सूत्रं कथं चेदः अत्र एः अच्, एः इत्युक्ते ई इत्यस्य पञ्चमी, ई इत्यस्य पञ्चमी वर्तते एः इत्युक्ते। धातोः इत्यधिकारे सूत्रमिदं। धातोः इत्यधिकारे अयं प्रत्ययः उच्यते। तर्हि धातोः अच् प्रत्ययः भवति इत्युच्यते। कस्मात् भवति? ई इत्युक्ते इदानीम् ई इत्यस्य पञ्चमी गृह्यते चेत् ईवर्णान्तः यः धातुः तस्मादेव, शब्दस्य स्वं रूपम् इति उक्तं किल, तर्हि इत्यस्मादेव, नाम इणगतौ इति धातुः भवति इणगतौ, तस्मादेव कदाचित् अच् प्रत्ययः स्यात्। अपेक्षते तु ची ची इति धातुद्वयम्। इदानीम् अन्येपि धातवः सन्ति, चीजि इत्यादिकं स्वीक्रियते चेत् अत्र ची इत्यत्र ईवर्णान्तः इत्युच्यते। ची इत्युक्ते अत्रापि ईवर्णान्तः अयं धातुः भवति। एवं सति किम् आयाति? ईवर्णान्तादपि धातोः अच् प्रत्ययः भवेत् इति। तर्हि ईवर्णान्तात् इति अतः कथमयमर्थः प्राप्तव्यः इति। एवं तस्मात् सूत्रमिदम् आरब्धम्। अवगतं किल? नाम केवलं स्वरूपमात्रं गृह्यते चेत् ई इत्यस्मादेव प्रत्ययः स्यात् अच् प्रत्ययः, तदन्तादपि अपेक्षते किल इत्युक्ते सूत्रम् आरब्धं येन विधिस्तदन्तस्य इति। नाम यत् शब्दस्वरूपम् उपादाय यः विधिः आरभ्यते सः तस्य भवति, तदन्तस्य च भवति। अत्र स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यतः स्वम् इत्यपि अनुवर्तते। एवं तर्हि स्वस्यापि भवति तदन्तस्यापि भवति इत्युच्यते। एवञ्च यत् शब्दस्वरूपम् इदानीम् ई इति शब्दस्वरूपम् अथवा धातुस्वरूपम् आदाय यः विधिः आरब्धः, नाम अच् इति विधिः आरब्धः, अच् प्रत्ययः, एवं किल, तर्हि सः अच् विधिः तस्य नाम ईवर्णस्य भवति, नाम ईवर्णात्मकः यः धातुः इण् गतौ इत्यादि धातुः
तस्य भवति तदन्तस्य नाम ईवर्णान्तस्य चीजी इत्यादीनामपि भवति इति एतदर्थम् इदं सूत्रम् एवम् अत्र वृत्तिः कथं वर्तते पश्यन्तु विशेषणं तदन्तस्य संज्ञा स्यात् वस्तुतः अर्थः अयमेव अर्थस्तु कः यत् शब्दस्वरूपमादाय यो विधिरारभ्यते सः तस्यापि भवति तदन्तस्यापि भवति तस्य नाम तस्य स्वरूपस्य भवति तदन्तस्यापि भवति तदन्तो नाम सः अन्ते यस्य नाम इदानीम् इकारान्तः इत्युक्ते इ अन्ते यस्य इत्युक्ते चि इति धातुः चि इति धातुः इकारः अन्ते अस्ति किल तद्रीत्या तर्हि यत् शब्दस्वरूपमादाय यो विधिरारभ्यते सः तस्य तदन्तस्य च भवति इति एतदर्थं येन विधिस्तदन्तस्य इति सूत्रमारब्धं सूत्रस्य अर्थोऽपि अयमेव परन्तु विशेषणं तदन्तस्य संज्ञा स्यात् इत्युक्तम् एवं विशेषणं तदन्तस्य संज्ञा स्यात् इति कथम् अयम् अर्थः लब्धः इति इदानीं ज्ञातव्यम् अस्माभिः वृत्तौ तावत् दीक्षितेन तथा उक्तं यत् शब्दस्वरूपमादाय यो विधिरारभ्यते स तस्य च तदन्तस्य भवति इति एतादृशरीत्या न लिखितं फलितांशः सः भवति चेदपि तथा अविलिख्य विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति लिखितम् एवं तर्हि विशेषणम् इति कथं लब्धम् इत्युक्ते इदानीं विधीयते इति विधिः येन इति करणे तृतीया इति वक्तव्यम् विशेषणम् इति शब्दः अत्र वृत्तौ कथम् आगतः इति तत्प्रति आदौ गन्तव्यम् अस्माभिः येन इति करणे तृतीया भवति एवं शास्त्रकर्ता यः भवति सः विधाने कर्ता भवति इति हेतोः तेन इदानीं धातोः इति सूत्रम् आरब्धम् विशेषणं नाम किं भवति विशेषयति वैशिष्ट्यं प्रदर्शयति इति खलु तर्हि विशेषणस्य मया यदा अस्माभिः एतद् व्याख्यातं किं मङ्गलश्लोके प्रथमदिने कक्षायां परो भुवो अवज्ञाने इत्यत्र अवज्ञाने इति विशेषणदानस्य किं तत्र तात्पर्यम् इत्युक्ते किमर्थं तत्र विशेषणं दत्तं विशेषणं किं करोति व्यावर्तयति अत एव विशेषणस्य नामान्तरमस्ति व्यावर्तकम् इति तदानीं मया उदाहरणं प्रदर्शितमासीत् नीलम् उत्पलम् इत्यादिकम् एवं सम्भवव्यभिचाराभ्यां स्यात् विशेषणम् अर्थवत् नाम विशेषणस्य व्यापारकः इतरव्यावृत्तिः इति एवं किल तर्हि प्रकृते पश्यन्तु धातोः इति अधिकारः अस्ति तर्हि धातोः यत् प्रत्ययः भवति अचोयत् इति वा अथवा एरच् इति अच् प्रत्ययः भवति धातोः इत्युच्यते अनन्तरं धातोः अच् प्रत्ययः भवति इत्युच्यते चेत् कस्मात् धातोः भवति इत्युक्ते इ इति वर्तते इकारान्तात् धातोः नाम इ स्वरूपकात् धातोः नाम इ स्वरूपं यस्य धातोः तस्य स्वस्य इति उक्तं किल तर्हि तस्मात् धातोः अच् भवति इति प्रथमतया लब्धम् अनन्तरम् इवर्णान्तधातोरपि तत्र वक्तव्यम् इति किल तर्हि इतरव्यावृत्तिः तर्हि यत्र इकारः इति यत् स्वरूपं दृश्यते इकारान्तञ्च यत् स्वरूपं दृश्यते चि जि इत्यादिषु तेन इतरव्यावृत्तिर्भवति नाम उकारान्तात् धातोः न भवति इति इतरव्यावृत्ति विशेषणस्य किमस्ति विशेषणस्य कः व्यापारः इतरव्यावृत्तिव्यापारः इति एवं तर्हि धातोः इति अधिकृत्य एरज् इति इकारेण करणेन करणं नाम करणस्य तत्र व्यापारवत् असाधारणं कारणं करणम् इत्युच्यते एवं व्यापारवत् असाधारणं कारणं करणम् इति तत्र यथा तत्र रामेण बाणेन हतो बाली इति बाणः भवति किल बाणः करणम् इत्युच्यते एवं बाणेन इत्यत्र या तृतीया भवति तत् करणमिति तर्हि करणे तृतीया इत्युक्तत्वात् करणत्वं कथम् इ धातु इकार इति अस्ति किल तर्हि धातोः इत्यधिकृत्य एरच् इत्यत्र इति सूत्रं यद्वर्तते तत्र इकारेण करणेन धातोः अच् प्रत्ययः भवति इत्युक्ते इकारेण करणेन धातोः अच् प्रत्ययः भवति इत्युक्ते अन्ये ये अकारान्तो वा उकारान्तो वा अन्ये ये अजन्तः धातवः तेषां व्यावृत्तिः भवति एवं व्यावृत्तिरेव फलं किल दशघटाः सन्ति
तर्हि दशघटाः सन्ति, तर्हि नीलं घटमानय इत्युक्ते इतरान् घटान् विहाय नीलमेव घटमानयति, इतरेषां व्यावृत्तिः तत्र भवति। तद्वत् प्रकृतेऽपि धातोः इति अधिकृत्य विधीयमानः अच् प्रत्ययः इकारेण करणेन इकारान्तात् धातोः इकाररूपधातोश्च भवति, इतरेषां व्यावृत्तिर्भवति इति सिद्धं किल। तर्हि करणे तृतीया इति कथनेन करणं नाम किं? व्यापारवत् असाधारणं कारणं करणमिति। उदाहरणम् आदौ कथयामि, तदनन्तरं करणस्य स्वरूपं यत् वर्तते विलिख्य प्रदर्शयिष्यामि। तर्हि पश्यन्तु, रामेण बाणेन हतो बालिः इत्यत्र बाणः इति यत् उच्यते अस्माभिः करणमिति, तत्र व्यापारवत्वे सति असाधारणकारणत्वं भवति चेदेव करणत्वम् इत्युच्यते। व्यापारवत्वे सति असाधारणकारणत्वं, व्यापारवत् असाधारणं कारणं करणम्, अथवा व्यापारवत्वे सति असाधारणकारणत्वं करणत्वम् इति। तर्हि व्यापारवान् अपि स्यात्, यत् फलं वर्तते तत्प्रति असाधारणं कारणमपि स्यात् तत् क्रियां प्रति, एवं किल। तर्हि हनधात्वर्थः कः इत्युक्ते प्राणवियोगानुकूलः व्यापारः। बाली हतः इत्युक्ते प्राणाः तस्य निर्गताः, प्राणानां वियोगः जातः। तर्हि प्राणवियोगानुकूलः यः व्यापारः वर्तते, यत् फलं प्राणवियोगः एव खलु, प्राणवियोगः फलं भवति, तर्हि तत् फलं प्रति असाधारणं कारणं बाणः एव स्यात्। अनन्तरं तत्र व्यापारोऽपि कश्चन स्यात् इत्युक्ते, पश्यन्तु, यदा बाणः प्रविशति शरीरे एवं, तर्हि बाणः शरीरे एवं प्रविशति चेत् क्रियतां कृपया। तत्र कश्चन व्यापारः भवति, नाम यदा बाणः शरीर नाम प्राणान् तावत् प्राणानां तावत् वियोगः भवति किल बाणेन, तर्हि प्राणाः निर्गच्छन्ति, ततः प्राग् बाणस्य कश्चन व्यापारः भवति। एवं रूपेण आगत्य आदौ शरीरस्य द्वेदीभवनं करोति, चर्म छित्त्वा अन्तः प्रविशति हृदये, एवं किल। अत्र चर्म छित्त्वा अन्तः प्रविशति हृदये, तदानीमेव प्राणानां योगः भवति। इदानीं बाणः तीक्ष्णः नास्ति इति मन्यताम्, अत्र शरीरे स्पर्शं कृत्वा पतति, स्पृष्ट्वा अधः पतति, तावता किं प्राणानां वियोगः भवति वा? नास्ति किल। अतः कश्चन व्यापारः स्यात्। तर्हि कः व्यापारः? शरीरस्य द्वेदीभवनानुकूलव्यापारः, चर्मच्छेदनानुकूलव्यापारेण युक्तः अयं बाणः, तादृशः व्यापारवान् अयं भवति। अतः शरीरस्य द्वेदीभवनानुकूलव्यापारवान् अथवा शरीरस्य नाम चर्मच्छेदनानुकूलव्यापारवान् अयं बाणः प्राणवियोगं प्रति असाधारणं कारणं भवति। नाम यदा तत् अन्तः प्रविष्टं हृदये, तदानीमेव प्राणाः निर्गताः इति तथा उच्यते किल। अतः तादृशं करणं नाम तदेव करणमित्युच्यते। तर्हि प्रकृते इकारः इकाररूपकरणेन धातोः विधीयमानः यः अच् प्रत्ययः भवति, एवं तर्हि विशेषणं नाम विशेषणस्य करणत्वम् इति अत्र उच्यते। करणत्वम् इति यदस्ति तस्मात् विशेषणम् इति शब्दः अत्र अस्माकं लब्धः। तर्हि धातोः इति अधिकृत्य यः एरच् इति इकारेण करणेन धातोः अच् प्रत्ययस्य विधानं क्रियते किल। तर्हि एरज् इति विशेषणेन एः इति नाम इकारात् धातोः इति विशेषणदानेन किं जातम्? अन्येभ्यः धातुभ्यः अच् प्रत्ययः न भवति इति इतरव्यावृत्तिः कृता। तर्हि तस्मात् तदेव इतरव्यावृत्तिः यथा तत्र विशेषणस्य इतरव्यावृत्तिः इत्युच्यते किल। विशेषणेनापि इदानीं नीलं घटमानय इत्युक्ते नीलघटं मात्रम् आनीयते, अन्ये च घटाः व्यावर्त्यन्ते इति हेतोः अत्रापि इकारात् धातोः अथवा इकाररूपधातोः अथवा इकारान्तात् धातोरेव प्रत्ययः भवति, येन विधिस्तदन्तस्य। तर्हि येन नाम करणेन इति, येन करणेन नाम विशेषणं यदस्ति, तर्हि यत् शब्दस्वरूपमादाय यो विधिरारभ्यते, एवं तत्र विशेषणं यदि दीयते, यत् शब्दस्वरूपम् आदाय यो विधिरारभ्यते इत्युक्ते विशेषणं यद् दीयते सः तस्य
नाम स्वं रूपम् इत्यतः सूत्रात् स्वम् इति अनुवृत्तम्। अतः स्वस्य नाम तस्य संज्ञा भवति, तदन्तस्यापि संज्ञा भवति। अत एव इकाररूपकरणेन धातोः इत्यधिकृत्य विधीयमानः अच् प्रत्ययः इकारात् धातोस्तु भवति, नाम इकाररूपधातोः भवति, तदन्तस्यापि संज्ञा भवति। तदन्तस्यापि नाम इकारान्तादिति। तर्हि ची जी इत्यादीनां धातूनाम् इकारः अन्ते वर्तते। इकारः अन्ते, तदन्तो नाम सः अन्ते यस्य इति तदन्तः इति तद्रीत्या वर्तते। तर्हि विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति। तर्हि विशेषणम् इति कथं लब्धं? करण इति कथनात् लब्धम् इति एतावत्पर्यन्तं जातम्। तत्र इतोपि अंशाः सन्ति, ते सर्वेपि अद्य समापयितुं न शक्यन्ते। अतः अवशिष्टांशान् श्वः कथयामि। एतावता तत्र नाम करणं नाम किम् इति अत्र स्क्रीन् द्वारा भवताम् एकवारं विलिख्य प्रदर्शयामि। महोदय, आम्, अस्य सूत्रस्य किं प्रयोजनम् इत्यपि एकवारं। तद् यतोपि सूत्रं न जातं खलु सम्पूर्णम्, अवशिष्टांशाः केचन सन्ति खलु, इतोपि सूत्रं न समाप्तं किल। तत्र सूत्रस्य प्रयोजनं तदेव, नाम यदा स्वं रूपं शब्दस्य शब्दसंज्ञा इति आदौ भवतां कृते समाधानं कथयामि। किं तत्र शास्त्री महोदय प्रश्नः पृष्टो वा? तत्र एवमस्ति, नाम अस्य सूत्रस्य प्रयोजनं किम् इत्युक्ते, इतः प्राग् अस्माभिः किं सूत्रं व्याख्यातं? स्वं रूपं शब्दस्य शब्दसंज्ञा। तर्हि स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यत्र किम् उक्तं? शब्दशास्त्रे अत्र शब्दस्य स्वं नाम रूपं संज्ञी भवति इति उक्तं किल। शब्दस्य स्वरूपं यदस्ति तस्य संज्ञा उच्यते, अतः स संज्ञी भवति इत्युक्तं। तर्हि यत्किमपि कार्यं शब्दस्वरूपम् आदाय उच्यते चेत् तस्यैव खलु संज्ञा स्यात्। एवं, परन्तु तदन्तस्यापि कार्यम् अपेक्षते। अतः तदन्तस्यापि कार्यं यथा स्यात् तदर्थं येन विधिस्तदन्तस्य इति सूत्रम् आरब्धम्। अवगतम्? यथा तत्र मया उदाहरणं दत्तं, धातोः इत्यधिकारे अच् प्रत्ययः वर्तते, तर्हि एरच् इति सूत्रमस्ति। तर्हि एरच् इति सूत्रमस्ति चेत् तेन सूत्रेण किं क्रियते? इकार इति, तत्र इकारस्य पञ्चमी भवति एः इति। तर्हि इकार शब्दस्वरूपम् नाम यत् शब्दस्वरूपम् आदाय यः विधिः आरभ्यते अज्विधिः, तर्हि तस्य भवति स्वं रूपं शब्दस्य शब्दसंज्ञा इति कथना। तर्हि तस्यैव भवति इत्युक्ते इकारमात्रात्, नाम इकाररूपधातोः मात्रात् अच् प्रत्ययः भविष्यति। अपेक्षते तु ची जी इत्यादि धातूनामपि यत्र इकारान्तः धातुः यत्र वर्तते। अतः तदन्तस्यापि यथा संज्ञा भवेत्, स्वस्य तु सिद्धैव स्वं रूपं शब्दस्य शब्दसंज्ञा, तदन्तस्यापि संज्ञा वक्तव्या। एतदर्थं येन विधिस्तदन्तस्य इति सूत्रम् आरब्धम्। तत्र विशेषणं तदन्तस्य संज्ञा स्यात् इति, विशेषण इति अंशः कथं लब्धः तदर्थम् अस्माभिः एवं व्याख्यातं। येन इत्युक्ते इयं तृतीया करणे तृतीया भवति। तर्हि कर्ता कः? इदानीं रामेण बाणेन हतो बाली इत्युक्ते बाणस्तावत् करणं भवति। एवं, बालिः यः वर्तते तस्य हनने करणं भवति बाणः, तर्हि कर्ता अवश्यं स्यात्, यतोहि करणं तावत् कर्तृअधीनं भवति किल। तर्हि कर्ता कश्चित् भवति, तस्य अधीनं करणं भवति। तर्हि प्रकृते करणे तृतीया इत्युच्यते चेत् कर्ता कः इत्युक्ते कर्ता पाणिनिरेव। पाणिनिना किं कृतं? धातोः इत्यधिकारः आरब्धः तृतीयाध्याये। धातु एवं, तत्र धातोः इत्यधिकारः आरब्धः। तर्हि धातुः इत्यधिकारम् आरभ्य अच् प्रत्ययस्य विधानं कृतं। तर्हि तदधीनतया तेन किं कृतं? एरच् इति इकारः तत्र करणत्वेन प्रयुक्तः, नाम इकारात् धातोः अच् प्रत्ययो भवति। तर्हि इकारात् भवति इत्युक्ते केवलम् एकमेव वा इति नैव। इकारात् धातोः यः इकाररूपधातोः यः अच् प्रत्ययः भवति स तदन्तात् अपि भवति। तदन्तात् नाम इवर्णान्तात् धातोरपि भवति इति सूचयति। एतदर्थं नाम ई शब्दस्वरूपमादाय प्रवर्तते यः विधि इत्युक्ते स्वं रूपं शब्दस्य शब्दसंज्ञा इति इकारमात्रस्य तत्र
संज्ञित्वं भवति चेत् तस्मादेव प्रत्ययः स्यात्। ची जी इत्यत्र इकारान्तः यः धातुः भवति ततः अपि तदन्तादपि अस्माकम् अच् प्रत्ययो अपेक्षते, अतः तदन्तस्यापि सा संज्ञा भवेत्। तदर्थं येन विधिस्तदन्तस्य इति सूत्रम् आरब्धम् इति वर्तते। तर्हि विशेषण इत्युक्ते करणम् इति उक्तं खलु, येन इति करणे तृतीया। तर्हि करणं नाम किम्? इतरव्यावर्तकं करणं। तत्र विशेषणं नाम इतरव्यावर्तकम्। इतरव्यावृत्तिरेव तस्य व्यापारः। तर्हि तादृशं नाम करण इति शब्देन लब्धं, व्यापारवत् असाधारणं कारणं करणं। तर्हि अत्रापि किं भवति? कश्चन व्यापारः वर्तते, इतरव्यावृत्तिः। इतरव्यावृत्तिरूप यत् फलमस्ति ततः प्राक् किं करोति? धातोः सर्वस्मादपि विधीयमानः प्राप्नोति इत्युक्ते न इकारान्तादेव प्राप्नुतं, इकारादेव धातोः प्राप्नोति इति करणेन तादृशरीत्या उक्त्वा इकारान्तात् धातोरपि भवति इति अन्येषां फलत्वेन उच्यते। यथा तत्र बाणः भवति किल, शरीरस्य द्वेदिभवनानुकूल व्यापारवत्वे सति प्राणवियोगं प्रति असाधारणकारणत्वं तस्य अस्ति इतिवत् अन्येषां व्यावृत्तिरेव अत्र असाधारणं कारणं, तत्फलं तदेव। तस्मात् विशेषणम् इति पदं करण इत्यस्मात् लब्धम् इति एतावत्पर्यन्तम् अस्माभिः व्याख्यातं। तत्र अवान्तरविषयाः अपि अत्र सन्ति इति अवगतं वा? स्पष्टं वा इदानीं? स्पष्टं महोदय, एवं, धन्यवादः। ओके। तर्हि इदानीं सारं कथयामि अद्यतनपाठस्य। एवं, यतोहि अवशिष्टांशः सर्वोपि पूरयितुं न शक्यते, तस्मात् श्वः अवशिष्टं कथयिष्यामि। तर्हि इदानीम् अस्माभिः कुतः आरब्धं? भवतां परयः नाम यदुक्तं, यः यत् पाठितं तत्र भवतामेव आसीत्, तत्र उदाहरणपुरस्सरं नवेति विभाषा इति सूत्रस्य प्रयोजनं प्रदर्शनीयं। तर्हि तत्र संक्षेपेण आदौ नवेति विभाषा इत्यत्र न इत्यनेन यो अर्थः गम्यते, वा इत्यनेन यो अर्थः गम्यते, निषेधः विकल्पश्च, अनयोः निषेधविकल्पयोः विभाषा संज्ञा भवति इति उक्त्वा कथं तत्र अर्थस्य संज्ञा इत्युक्ते स्वरूपं शब्दस्य शब्दसंज्ञा इति नवाशब्दयोः कदाचित् संज्ञा स्यात्, अतः इति शब्दः तत्र प्रयुक्तः इति अयमपि विषयः प्रतिपादितः। ततः परम् उदाहरणं नाम कुत्र अस्य प्रवृत्तिः इति। एवं, किञ्च किमर्थमिदं सूत्रम् इत्युक्ते तत्र इदमासीत् किल, मेध्यो पशुः अनड्वान् विभाषित इत्यत्र याज्ञिकप्रयोगे लोके च विभाषा नाम विभाषा इत्यनेन विकल्पः उच्यते। एवं, अत्र तु निषेधस्यापि विभाषा संज्ञा वक्तव्या, तदर्थं सूत्रम् आरब्धमासीत्। अतः इदानीं किं जातं तत्र? तर्हि प्राप्तविभाषा, शास्त्रे तावत् विभाषा त्रिविधा भवति, प्राप्तविभाषा, अप्राप्तविभाषा, उभयत्र विभाषा च। एवं, तत्र पश्यन्तः भवन्तु। प्राप्तविभाषा, अप्राप्तविभाषा, उभयत्र विभाषा इति। तर्हि प्राप्तविभाषायां कथं भवति? किम् उदाहरणं दत्तम् अस्माभिः? नाम द्वन्द्वे च इत्यनेन निषेधः प्राप्तः। तर्हि तत् प्राप्तांशे विभाषा आरब्धा, विभाषा जसि इति। वर्णाश्रमे इतरे, वर्णाश्रमे इतराः इति सर्वनामसंज्ञायाः विकल्पः तत्र आरब्धः। तत्र प्राप्तः नाम निषेधः प्राप्तः आसीत्। तर्हि प्राप्ते विकल्पः आरब्धः। अनन्तरं ततः भवति अप्राप्तविभाषा, तीयस्य नित्सूपसंख्यानम् इति द्वितीयस्मै रूपद्वयं साधनीयं। तर्हि तीय इत्यस्य, तीय इति प्रत्ययः खलु, तर्हि तीयप्रत्ययान्तस्य तत्र तीयप्रत्ययस्य सर्वादिगणे पाठः नास्ति। तर्हि तत्र सर्वनामसंज्ञा न सिद्ध्यति। सर्वनामसंज्ञा न सिद्ध्यति चेत् ञ् इत्यस्य स्थाने चतुर्थी एकवचने नाम यत्र यत्र ङित्वम् अस्ति, नित्सूपसंख्यानं, तर्हि चतुर्थी एकवचने, सप्तमी एकवचने इत्यादिषु, अनन्तरं पंचमी षष्ठी यत्र वर्तते तत्र सर्वत्रापि ये विशेषरूपेण आदेशः प्राप्नोति, यथा ङे इत्यस्य स्मै इत्यादेशः इत्यादिरीत्या, ङसि इत्यस्य स्मात् इति आदेशः, तर्हि एतादृशरीत्या तत् न प्राप्नोति। तर्हि अप्राप्ते विभाषा आरब्धा विकल्पेन भवति। तर्हि अप्राप्तविभाषा इति द्वितीयस्मै, द्वितीयाय, द्वितीयस्मात्, द्वितीयात् इत्यादिरीत्या तत्र उदाहरणानि सन्ति। अनन्तरम् उभयत्र विभाषा इत्यत्र किम् इत्युक्ते विभाषा श्वेः इति अस्ति।
तत्र किं कृतं विभाषाश्वेः इति सूत्रेण लिटि यङि च श्वी धातुः वर्तते तस्य सम्प्रसारणं विहितं तर्हि लिटि एव पश्यन्तु तत्र यङ् तावत् तत्र पुनः अन्यदेकम् उदाहरणं भवति अत्रैव अस्माकं स्पष्टता वर्तते तावती एव किमित्युक्ते लिटि अपि एकस्मिन् अंशे प्राप्नोति एकस्मिन् अंशे न प्राप्नोति कथं यदा असंयोगाल् लिट् कित् इति सूत्रेण असंयोगात् परः अपित् लिट् कित् भवति इत्युच्यते चेत् नल् इति प्रथम एकवचने वर्तते किल प्रथमपुरुषे एकवचने नल् इति टिपः स्थाने आगच्छति तर्हि तत्र पित्वम् अस्ति टिपः टिप् इति पित् भवति पकारः इति तर्हि पितः स्थाने आगच्छति इति हेतोः अयं तु भवति पित् तर्हि कित् न भवति अपित् लिट् एव कित् भवति इत्युक्ते अतुस् उस् इत्यादिषु अपित् लिट् यत् वर्तते तत्र कित्वस्य विधानमस्ति इति किदंशे वचिस्वपेयजादीनां किति इति सूत्रेण श्विधातोः सम्प्रसारणं नित्यतया प्राप्नोति पित् इति स्थले पित्सु तु एकवचनादिषु पित्सु किं भवति न प्राप्नोति एव यतोहि तत्र कित्वं नास्ति तत्र अत्र यत्र न प्राप्नोति अनन्तरम् एकत्र प्राप्नोति द्विवचन बहुवचनादिषु तर्हि तत्र किं जातम् एकस्मिन् अंशे नाम एकत्रैव सूत्रे एकस्मिन् अंशे प्राप्नोति एकस्मिन् अंशे न प्राप्नोति इति कृत्वा उभयत्र विभाषा इयं भवति इति अर्थः तर्हि कथं तत्र अस्य सूत्रस्य उपयोगः यत्र तु प्राप्तविभाषा मात्रमस्ति तत्र प्राप्त्यंशः यः वर्तते यतोहि विभाषा इत्यनेन अस्माभिः निषेधोऽपि उक्तः विकल्पोऽपि उक्तः तर्हि अंशद्वयमपि विधेयम् एकः अंशः विधीयते इति नास्ति अंशद्वयं निषेधः अनन्तरं तत्र भवनांश उभयमपि विधेयमेव इति हेतोः यत्र तु इदानीं प्राप्तविभाषा यत्र वर्तते यथा अस्माभिः प्रथम उदाहरणं दत्तं किं तत् प्राप्तविभाषायाः विभाषा जसि इति तत्र प्राप्तविभाषायां भवनांशः तत्र वर्तते एव तर्हि भवनांशः यदा अस्ति एव तर्हि तत्र अर्धांशः केवलम् अभवनांशः विधेयः इति न भवति किल सूत्रं प्रवर्तते इत्युक्ते पूर्णतया एव प्रवर्तते तर्हि तत्र अंशद्वयं प्रतिपादनीयं तत्र एकस्य तु पूर्वमेव तत्र सिद्धता वर्तते भवनांशस्य तत्र अस्य उपयोगः नास्ति तर्हि अप्राप्तविभाषायां टीयस्य नित्सु उपसंख्यान इत्यादिषु तत्र अप्राप्तांशः तत्र स्वतः वर्तते सिद्धः तर्हि तत्रापि निषेधः अनन्तरं भवनांशः एतद् विधेयं परन्तु एकः अंशः सिद्धः एव तर्हि तत्र वक्तुं न शक्यते अतः यत्र उभयत्र विभाषा भवति एकस्मिन्नेव एकत्रैव भवनांशोऽपि अस्ति अभावांशोऽपि अस्ति तादृशे स्थले एव एतद्द्वयं विधातुं शक्यते इति हेतोः विभाषाश्वे इत्यत्र पित्सु तावत् आदौ पित्सु तावत् न प्राप्नोति अतः तत्र भवनांशं विधाय स च विकल्पेन भवति इत्युच्यते यतोहि तत्र पित्सु प्राप्तिरेव नास्ति किल वचिस्वपेयजानां किति इति न प्रवर्तते अतः पिदंशे किं क्रियते अत्र अनेन विभाषास्वे इति सूत्रेण आदौ भवति इति प्रतिपादनीयं यतोहि न प्राप्नोति भवति इति प्रतिपाद्य नाम यद् भवति तद् न भवत्यपि नाम निषेधांशोऽपि तत्र उच्यते विकल्पः अपि तत्र जातः अनन्तरं कित्सु तावत् नित्यतया प्राप्नोति किल तत्र प्राप्ते निषेधः आदौ यतोहि तत्र निषेधः नास्ति प्राप्तिरेव अस्ति अतः तत्र निषेधः वक्तव्यः आदौ निषेधांशः उच्यते तर्हि निषेधांशः उच्यते चेत् न स्यादेव इत्युक्ते पुनः विकल्पः क्रियते प्राप्नोति नाम भवत्यपि इति तर्हि एतादृशस्थले एव नवेति विभाषा इति सूत्रस्य तत्र प्रवृत्तिर्भवति यत्र उभयत्र विभाषा अस्ति अतः तत्र अभावांशम् उक्त्वा भवति इत्यंशोऽपि तत्र अनुद्यते इति कारणात् तत्र विकल्पेन भवति इति तस्मात् उभयत्र विभाषास्थले इदं सूत्रं प्रवर्तते तर्हि नवेति विभाषा इति नवाशब्दयोः संज्ञा कुतो न भवति अर्थयोरेव किमर्थम् इत्युक्ते तस्मिन् प्रसङ्गे स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रं नाम तत् सूत्रबलात् तत्र तादृशः अर्थः अस्माभिः चिन्तितः नाम न इत्यस्य वा इति शब्दस्य वा संज्ञा भवति किल शब्दशास्त्रे शब्दस्य प्राधान्यमिति तर्हि बोधकं सूत्रं कौमुदिकारेण अग्रे तावत् व्याख्यातं स्वं रूपं शब्दस्य शब्दसंज्ञा तर्हि स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रेण शब्दस्य स्वं रूपं यद् भवति तत्
संज्ञी भवति, तस्यैव संज्ञा विधीयते। किमर्थम् इत्युक्ते लोके यद्यपि अर्थेन कार्यं सिद्ध्यति, लोके जलमानय इत्यादि मया अत्र उदाहरणं प्रदर्शितं। घटमानय इत्युक्ते घटशब्दः नैव आनीयते, घटपदार्थः आनीयते खलु। तर्हि नाम तस्य वाच्यः यः अर्थः पदार्थः, तर्हि तत्र लोके तावत् यथा भवति तद्वत् शास्त्रे अग्नेर्ढक् इत्यादिकं यद् वक्तव्यं नाम ढगादि प्रत्ययाः, ते प्रत्ययाः अंगारादि नाम तद्वाच्यात् अंगारादि तद्वाच्यं यद् अंगारादिकम् अस्ति ततः न भवति। तर्हि प्रातिपदिकादित्यधिकारः अस्ति। तर्हि प्रातिपदिकाद इत्युक्ते अग्नि इति प्रातिपदिकाद यथा भवति तर्हि तदर्थवाचकेभ्यस्तु भवितुम् अर्हति किल। तर्हि वह्निः अनल इति शब्द नाम ये अन्ये शब्दाः सन्ति पर्याय शब्दाः, तेभ्यः अपि कदाचित् प्रसक्तिः स्यात्, अतिप्रसक्तिः। अथ तद्वारणाय उक्तं शब्दस्य स्वं रूपं यदस्ति तदेव संज्ञे। अतः अग्नेर्ढक् इत्युक्ते अग्निशब्दादेव भवति इत्यादि रीत्या अस्माभिः प्रतिपादितम्। परन्तु तत्र अशब्दसंज्ञा इत्युक्तं किमर्थं ददः? शब्दशास्त्रेया संज्ञा तां विना इति। तर्हि शब्दशास्त्रेया संज्ञा तां विना इत्युक्ते शब्दशास्त्रे इदानीं दाधाग्वदामिति घुसंज्ञा विहिता। तर्हि दारूपा धारूपाश्च घुसंज्ञा स्युः दाब्दैपो विना इति उच्यते। तर्हि घु इति तत्र वर्तते किल। तर्हि स्वरूपस्य संज्ञा भवति इत्युक्ते घु इति स्वरूपस्यापि घुसंज्ञा कदाचित् स्यात्। तर्हि घु इति स्वरूपं कुत्र वर्तते? घु शब्दे इति धातुः भवति। तर्हि घुशब्दे इति यः धातुः तस्यापि कदाचित् घुसंज्ञा स्यात्। अतः उक्तं शब्दशास्त्रे या संज्ञा तां विना। तत्र षष्ठीसमासः नास्ति, शब्दस्य संज्ञा शब्दसंज्ञा इति नास्ति, शब्दे संज्ञा। शब्दशब्दः अत्र किं परः? नोट् एप्लिकेबल्। एवं यु आर् रैट्। एवं च शब्दशब्दः अत्र शब्दशास्त्रपरः। तर्हि शब्दशास्त्रे या संज्ञा तां विना एवं इति तत्र व्याख्यातम्। अनन्तरं यथा तत्र तेन सूत्रेण किम् उक्तं? शब्दस्य स्वं रूपमेव संज्ञी भवति इत्युक्ते स्वरूपात् तु कार्यं सिद्ध्यति, नाम तस्य अनुपूर्वी नाम अग्नेर्ढक् इत्युक्तं। तर्हि ततः सिद्ध्यति, परन्तु क्वचित् तदन्तादपि शास्त्रे कार्यं साधनीयम्। एवं अतः येन विधिस्तदन्तस्य इति सूत्रमारब्धं, नाम विशेषणं तदन्तस्य संज्ञा स्यात्। नाम यच्छब्दस्वरूपमादाय यो विधिरारभ्यते सः तस्य तु भवति स्वं रूपमिति बलात्, तदन्तस्यापि भवति इति अनेन सूत्रेण उच्यते। एवं तर्हि तत्र विशेषणम् इति पदं कथं लब्धम् इत्युक्ते करणे तृतीया वर्तते। करणञ्च व्यापारवत्वे सति असाधारणकारणत्वं करणत्वम् इति उच्यते। तद्बलात् विशेषणम् इति अर्थः लब्धः, नाम इतरव्यावृत्तिः। तर्हि तत् कथमत्र शास्त्रे इत्युक्ते धातोः इत्यधिकारे पाणिनिना इकारेण एरचिति सूत्रमस्ति, इकारेण करणेन अच् प्रत्ययस्य विधानं कृतं। तर्हि इतरेषां व्यावृत्तिः भवति। इकारान्तात् धातोः इकारस्वरूपकात् धातोः भवति, परन्तु अन्ये ये धातवः सन्ति ईवर्णान्त भिन्नाः तेभ्यः अच् प्रत्ययो न भवति इति इतरेषां व्यावृत्तिः फलमत्र करणत्वेन इत्यादि रीत्या एतावत्पर्यन्तम् अस्माभिः व्याख्यातम्। इतोपि तत्र अंशाः सन्ति, ते श्वः प्रतिपादयिष्यन्ते। यथा समयम् अत्र तत्र वयम् उपस्थिताः भवेम। अनन्तरं तत्र अद्य प्रायः तथा समस्या न जाता, स्क्रीन् शेरिङ्ग् इत्यादि